कस्मिंश्चित् वनप्रदेशे बहुमत्स्यसमाकुलं किञ्चित् सरः आसीत्। तत्र कश्चित् बकः प्रतिदिनं मत्स्यान् खादितुं गच्छति स्म, किन्तु वृद्धत्वात् सः इदानीं मत्स्यान् ग्रहीतुं न शक्नोति स्म। एवं क्षुधया व्याकुलः सः एकदा स्ववार्धक्यं शोचन् रोदनस्य नाटकं कुर्वन् आसीत्। तदा कश्चित् कर्कटः तत्र आगतः। सः बकं निरन्तरम् अश्रूणि मुञ्चन्तं दृष्ट्वा वदत्, मातुल, अद्य भवान् पूर्ववत् आनन्देन भोजनं न करोति, नेत्राभ्यां च अश्रूणि मुञ्चन् उपविष्टः अस्ति। अस्य किं कारणम्? बकः अतीव चातुर्येण मधुरवाण्या च अवदत्, मित्र, त्वं सत्यं वदसि। मम मत्स्यान् भक्षयितुं विरक्तिः जाता अस्ति। इदानीमहम् अनशनं करोमि, अतः एव समीपे आगतानपि मत्स्यान् न ग्रह्णामि। बकस्य एतदकस्मात् जाग्रतं वैराग्यं वस्तुतः एकं छलमेव आसीत्। एतादृशानां धूर्तानां कृते एव नीतिशास्त्रे कथितमस्ति, दुर्जनः प्रियवादी च नेतद्विश्वासकारणं, मधु तिष्ठति जिह्वाग्रे हृदये तु हलाहलम्। अर्थात दुष्ट व्यक्ति यदि मीठा भी बोले तो भी उस पर कभी विश्वास नहीं करना चाहिए। उसकी जीभ के अग्रभाग पर तो शहद होता है, लेकिन उसके हृदय में भयंकर विष भरा होता है। कर्कटः एतत् श्रुत्वा अपृच्छत्, मातुला, अस्य वैराग्यस्य किं कारणम्? बकः अवदत्, मित्र, वार्ता इयमस्ति यत् मया अस्मिन्नेव सरसि जन्म प्राप्तं, बाल्यात् अत्रैव निवसामि, अत्रैव च मम आयुः व्यतीता। अस्मिन् सरसि अत्रत्येषु जलचरेषु च मम अतीव स्नेहः अस्ति। किन्तु मया केनचित् दैवज्ञेन श्रुतं यत् इदानीं महान् अकालः भविष्यति। शनैश्चरः यदा शकटाकारं रोहिणीतारकमण्डलं भीत्वा शुक्रेण सह एकस्यां राशौ गमिष्यति, तदा 12 वर्षाणि यावत् वृष्टिः न भविष्यति। एतत् सरः शीघ्रमेव शुष्कं भविष्यति, मम च सर्वे बालसखायाः मरिष्यन्ति। तेषां वियोगदुःखस्य कल्पनया एव अहमेतावत् रोदिमि। कर्कटः बकस्य मुखात् एतां वार्तां श्रुत्वा अन्येभ्यः सर्वेभ्यः मत्स्येभ्यः अपि अस्याः भावी आपदः सूचनाम् अयच्छत्। सूचनां प्राप्य जलाशयस्य सर्वे जलचराः बकं परितः वेष्टयित्वा अपृच्छन्, मातुल, किं केनापि उपायेन अस्माकं रक्षा भवितुमर्हति? बकः तेभ्यः एकस्य बृहत् जलाशयस्य प्रलोभनमयच्छत्, अकथयच्च यत् सः तान् स्वपृष्ठे उपवेश्य तत्र नेष्यति। जलचराः स्वस्य स्वाभाविकशत्रोः बकस्य मधुरवचनेषु वशीभूताः तस्मिन् अन्धविश्वासम् अकुर्वन्। अत्र एषः श्लोकः पूर्णतः चरितार्थः भवति। न विश्वसेद् अविश्वसस्ते, विश्वस्ते अपि न विश्वसेत्, विश्वासात् भयमुत्पन्नं मूलानि अपि निकृन्तति। अर्थात जो विश्वास की योग्य न हो उस पर तो कभी विश्वास नहीं करना चाहिए, और जो विश्वास पात्र हो उस पर भी अंधविश्वास नहीं करना चाहिए। अनुचित विश्वास से उत्पन्न हुआ संकट मनुष्य को जड़ से नष्ट कर देता है। सर्वे मत्स्याः बकं सर्वतः अघेरयन् प्रथमं माम् इति च कोलाहलम् अकुर्वन्। सः दुष्टः बकः सर्वान् पर्यायेण स्वपृष्ठे उपवेश्य जलाशयात् किञ्चित् दूरं नयति स्म। तत्र च एकस्यां शिलायां तान् आहत्य मारयति स्म। तान् खादित्वा सः सुखेन प्रत्यागच्छति स्म। कतिपयदिनेभ्यः अनन्तरं कर्कटः बकमवदत्, मातुल, मया सह तव प्रथमं मेलनं जातमासीत्, अद्य ममपि उद्धारं कुरु। कर्कटस्य वार्तां श्रुत्वा बकः अचिन्तयत्, प्रतिदिनं मत्स्यान् खादित्वा मम मनः खिन्नं जातं। कर्कटस्य मांसम् अद्य व्यञ्जनस्य कार्यं करिष्यति। एषः बकस्य अत्यधिकः लोभः एव आसीत्, येन अन्ततः तस्य विनाशम् आमन्त्रितम्। लोभात् क्रोधः प्रभवति, लोभात् कामः प्रजायते, लोभान् मोहश्च नाशश्च, लोभः पापस्य कारणम्। अर्थात लोभ लालच से ही क्रोध उत्पन्न होता है, लोभ से ही अनुचित इच्छाएं जन्म लेती हैं, लोभ से ही मोह और अंत में विनाश होता है। अतः लोभ ही सभी पापों और नाश का मूल कारण है। इति विचिन्त्य बकः कर्कटं स्वग्रीवायाम् उपविष्टवान्। यदा कर्कटः दूरादेव शिलायां मत्स्यानाम् अस्थिनां पर्वतं दृष्टवान्, तदा सः बकस्य वास्तविकम् अभिप्रायं ज्ञातवान्। सः अपृच्छत्, मातुल, सः जलाशयः इदानीं कियत् दूरः अस्ति? बकः अचिन्तयत् यत् इदानीमस्मै सत्यवार्तां कथने कापि हानिः नास्ति। सः अवदत्, भो कर्कट, अपरस्य जलाशयस्य वार्ताम् इदानीं विस्मर। इदानीं तवपि कालः आगतः। अस्यामेव शिलायां प्रहरित्य त्वामपि मारयिष्यामि। एतत् श्रुत्वा एव कर्कटः ज्ञातवान् यत् अनेन दुष्टबकेन सह इदानीं दयायाः विनयस्य वा न अपितु कठोरतायाः एव व्यवहारः उचितः अस्ति। यतः कृते प्रतिकृतं कुर्याद् हिंसिते प्रतिहिंसितं तत्र दोषं न पश्यामि, शठे शाठ्यं समाचरेत्। अर्थात जो जैसा उपकार या अपकार करे उसके साथ वैसा ही व्यवहार करना चाहिए। हिंसा करने वाले के साथ प्रतिहिंसा करने में कोई दोष नहीं है। अर्थात दुष्ट के साथ दुष्टता का ही व्यवहार करना चाहिए। बकः वार्तां कथयनेव आसीत् यत् कर्कटः स्वस्य तीक्ष्णैः नखैः बकस्य कोमलां ग्रीवां दृढं गृहीतवान्, तां च कन्धरात् पृथक् कृतवान्।
बकः तत्रैव छटपटायमानः मृतः। कर्कटः तस्य मृतबकस्य छिन्नां ग्रीवामादाय स्वस्य पूर्वतनं सरः प्रत्यागतवान्। अन्येभ्यः जलचरेभ्यः अपि बकस्य सत्यतां निवेदितवान्। सः अवदत्, इदानीं चिन्तायाः कापि वार्ता नास्ति, यूयं सर्वे अत्र आनन्देन निवसिष्यथ। येन प्रकारेण एकस्य लुब्धस्य धूर्तबकस्यान्तः एकेन क्षुद्रेण कर्कटेन अभवत्। पञ्चतन्त्रस्य रचयिता पण्डित विष्णुशर्मा अस्याः कथायाः सारम् एतस्य श्लोकस्य माध्यमेन यच्छति। भक्षयित्वा बहून् मत्स्यान् उत्तमाधममध्यमान् अतिलौल्यात् बकः कश्चिद् मृतः कर्कटग्रहात्। अर्थात श्रेष्ठ, मध्यम और निम्न तीनों प्रकार की बहुत सी मछलियों को खाकर भी तृप्त न होने वाला वह बगुला अंततः अपने अत्यधिक लालच के कारण एक केकड़े के हाथों मारा गया। यदि आपको ये कथा पसंद आती है तो कृपया हमारे YouTube चैनल @mmv34666 को लाइक, सब्सक्राइब और साझा करें। धन्यवाद।